इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। भूपेन्द्र पटेलः गुजरात राज्यस्य नूतन मुख्यमंत्री रूपेण शपथवचनं स्वीकृतवान्। प्रधानमंत्री नरेन्द्र मोदी श्वः उत्तर प्रदेशस्य अलीगढ़ इत्याख्ये जनपदे राजा महेन्द्र प्रताप सिंह इत्याख्यस्य राज्यस्तरीय विश्वविद्यालयस्य आधारशिलां संस्थापयिष्यति। उपराष्ट्रपतिः वेंकैया नायडूः प्रौद्योगिक संस्थानानि विद्यार्थिषु नवाचार उद्यमशीलता प्रयोग भावनायाश्च संचाराय समाहूतवान्। भारते साम्प्रतं यावत् 38,00,470,00,000+ अपि अधिकानि कोरोना सूच्यौषधानि जनेभ्यः प्रदत्तानि सन्ति। स्वस्थतामिति 45.97% संजाता। संयुक्त राष्ट्र सुरक्षा परिषदः महासचिवः एंटोनियो गुटेरेस वर्यः अफगानिस्ताने मानवीय आवश्यकताम् आलक्ष्य एकम् उच्चस्तरीय सम्मेलनम् आह्वयति। अपि च बंगाल खात्यां समुपजात आपीडः अद्य प्रातः उत्तर ओडिशा तटम् अतिक्रान्तः। ऋतुविज्ञान विभागेन महाराष्ट्रस्य नैकेषु अतिवृष्टि संभाविता। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, सामाजिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। गुजरातस्य घटलोडिया इत्येतत् विधानसभा क्षेत्रात् विधायकः भूपेन्द्र पटेलः गुजरात राज्यस्य नूतन मुख्यमंत्री रूपेण शपथवचनं स्वीकृतवान्। तत्रत्य राज्यपालः आचार्यः देवव्रतः तस्मै पदगोपनीयतायाः प्रतिज्ञां समाकारयत्। भाजपा दलीयो वरिष्ठ नेता केन्द्रीय गृह सहकारिता मंत्री श्री अमित शाहः, मध्यप्रदेशस्य मुख्यमंत्री शिवराज सिंह चौहानः, गोवा राज्यस्य मुख्यमंत्री प्रमोद सावंतः, हरियाणा राज्यस्य मुख्यमंत्री मनोहर लाल खट्टरः, अन्ये गणमान्य जनाश्च तत्र समुपस्थितः आसन्। अस्मदीय अहमदाबाद वार्ताहर समसूचयत् यत् श्री भूपेन्द्र पटेलः गुजरातस्य 17 मुख्यमंत्री रूपेण शपथं स्वीकृतवान्, अथ च मुख्यमंत्री कार्यालयं गत्वा कार्यभारमपि स्वीकृतवान्। प्रधानमंत्री नरेन्द्र मोदी श्वः उत्तर प्रदेशस्य अलीगढ़ इत्याख्ये जनपदे राजा महेन्द्र प्रताप सिंह इत्याख्यस्य राज्यस्तरीय विश्वविद्यालयस्य आधारशिलां संस्थापयिष्यति। अवधेयास्पदं तथ्यमिदं यत् उत्तर प्रदेश प्रशासनं महतः स्वतंत्र सेनानिनः, शिक्षाविदः, समाज परिष्कर्तुः राजा महेन्द्र प्रताप सिंहस्य संस्मृतौ अमुं विश्वविद्यालयं संस्थापयति। द्विनवति प्रहलमिते स्थाने संस्थाप्यमानः अयं विश्वविद्यालयः अलीगढ़ जनपदस्य कोल तहसील इत्येतद् अन्तर्गतं लोढा अथ च मुसेपुर करीम जरौली ग्रामे संस्थापयिष्यते। अयं विश्वविद्यालयः अशेषे हि अलीगढ़ जनपदे 95,300 विद्यालयेभ्यः मान्यतां प्रदास्यते। प्रधानमंत्री मोदी उत्तर प्रदेशस्य रक्षौद्योगिक वीथिकायाः अलीगढ़ नोड अथ च राजा महेन्द्र प्रताप सिंह इत्येतत् राज्यस्तरीय विश्वविद्यालयस्य प्रदर्शनीम् अपि अवलोकयिष्यति। उपराष्ट्रपतिः वेंकैया नायडूः प्रौद्योगिक संस्थानानि विद्यार्थिषु नवाचार उद्यमशीलता प्रयोग भावनायाश्च संचाराय समाहूतवान्। उपराष्ट्रपतिः नायडूः उक्तवान् यत् अन्तर्जालीय माध्यमेन कक्षाः चिरस्थायिन्यः नैव सन्ति, यतोहि अन्तर्जाल माध्यमेन स्वीकृत कक्षाः न खलु कदापि साक्षात् कक्षासु अन्तर्भविष्यन्ति।
पुद्दुचेरी तकनीकी विश्वविद्यालयम् अभियांत्रिकीय महाविद्यालयत्वेन प्रोन्नतीकरण संबंधी उद्घाटन समारोहे श्रीनायडुः उक्तवान् यत् कोरोना महामार्यावधौ शिक्षा क्षेत्रं खलु सर्वाधितया प्रभावितं जातम्। अपि च शैक्षिक प्रक्रिया सर्वाधिकरूपेण प्रभाविता अस्ति, किन्तु संकट समयः खलु अधुना सम्पन्नतां याति। अपि च देशे प्रचाल्यमाणे विश्वस्य बृहत्तमं सूच्यौषधाभियानेन वयम् अमुं वैश्विक संक्रमणं धूलीसात् कर्तुं आशान्वितः स्मः। श्रीनायडुः अचकथत् अन्तर्जालीय कक्षाः विद्यालयीय कक्षायाः विकल्पः नैव भवितुम् अर्हन्ति। तेन कथितं यत् विद्यार्थिभिः शीघ्रातिशीघ्रं विद्यालयेषु महाविद्यालयेषु च प्रति गन्तव्यम्। उपराष्ट्रपतिना श्रीनायडुना आशा अभिव्यक्ति कृता यत् पुद्दुचेरी सूच्यौषधाभियाने अन्य राज्येभ्यः एकम् उदाहरणं समुपस्थापयिष्यति। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारते राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतम् अष्टत्रिंशत् लक्षाधिक चतुस्सप्तति कोटितः अपि अधिकानि कोरोना प्रतिरोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि सन्ति। स्वास्थ्य मन्त्रालयेन उक्तं यत् विगते अहोरात्रे अष्टत्रिंशत् सहस्राधिक त्रिपञ्चाशत् लक्षाधिकानि सूच्यौषधानि वितरितानि सन्ति। मन्त्रालयेन कथितं यत् गतचतुर्विंशतिहोरास् सप्ताशीत्यधिक षड्शतोत्तर सप्तत्रिंशत् सहस्र जनाः अस्मात् रोगात् विमुक्ताः। स्वस्थतामिति 45.97% संजाता। साम्प्रतं यावत् 24,00,000+ अपि अधिक जनाः अस्मात् संक्रमणात् स्वस्थीभूताः। केन्द्र प्रशासनेन अद्योक्तं यत् राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च 70,00,270,00,000+ अपि अधिकानि कोरोना प्रतिरोधी सूच्यौषधानि प्रदत्तानि सन्ति। केन्द्रीय स्वास्थ्य मन्त्रालयेन उक्तं यत् इदानीमपि राज्येषु केन्द्रशासित प्रदेशेषु च 90,00,000+ सूच्यौषधानि उपलब्धानि सन्ति। संयुक्त राष्ट्र सुरक्षा परिषदः महासचिवः एंटोनियो गुटेरस वर्यः अफगानिस्ताने मानवीय आवश्यकताम् आलक्ष्य एकम् उच्चस्तरीय सम्मेलनम् आह्वयति। एकया संचार संस्थया संसूचितं यत् उपवेशनं महत्वपूर्णतां भजते यदा युद्धग्रस्त देशे 34 प्रान्तेषु 27 प्रान्ताः तीव्र कुपोषणस्य आपतचिह्नम् अतिक्रान्ताः। विश्व खाद्य कार्यक्रमः ट्वीट माध्यमेन अलिखत् यत् 5 वयोवर्ति बालकेषु प्रायः अर्धबालाः 25% गर्भवत्यः अथ च स्तनपान कर्तृ महिलाभ्यः आगामि 12 जीवन रक्षक पोषण संबंधी सहायतायाः आवश्यकता अस्ति। इतः प्राक् महासचिवः गुटेरस वर्यः उक्तवान् आसीत् यत् अफगान बालेभ्यः महिलाभ्यः पुरुषेभ्यश्च अन्ताराष्ट्रिय समुदायात् समर्थनस्य ऐक्यस्य च आवश्यकता अस्ति। बंगाल खात्यां समुपजात आपीडः अद्य प्रातः उत्तर ओडिशा तटम् अतिक्रान्तः। अनेन कारणेन गत 24 ओडिशायाः नैकेषु क्षेत्रेषु धारासारवृष्टिः जाजायते। ऋतुविज्ञान विभागेन अपि नैकेषु क्षेत्रेषु अतिवृष्टिः संभाविता। ऋतुविज्ञान विभागेन मुम्बई, ठाणे, पालघर इत्येतद् स्थलानि समेत्य महाराष्ट्रस्य नैकेषु स्थलेषु अतिवृष्टिः संभाविता अस्ति। बंगालखात्यां समुपजात आपीडः अद्य प्रातः उत्तर ओडिशा तटम् अतिक्रान्तः। इति वार्ताः।